कदंडौलदानं मेघश्यामं सुमनिमकुटं वेदवस्त्रं सुभांगं जाये देवं विजतधनुजं सूत्रवज्रासमेतं विश्वक्सेनं चतुर्बाहुं सिंहजगं कालभूतेददातनः महेरणायच्छसि योगस्युतमोहदः उषतीरवमादरः उषतीरवमादरः तस्मारं नमः यस्य क्षयाय जन्मद आभोजनेदानः श्रिये ध्यानस्त्रियान्वियाय श्रमयोजकृत्योददाने श्रियं वदानां सुरत्वानि भवन्तु सच्चा संग्रामे तत्रो हरि ओं महालक्ष्मीमावाहयामि पद्मावती विमावाहयामि नोदयामि अन्नाचार्या विभक्तिर्गानहन्ना पापमुग्रायमाने किञ्चित् धैर्यं पापं जातस्वमे कन्यदत्पावमानि ब्रह्मं मंगलास्नानं च देवभागमूर्जस्पति वैस्पति प्रजापतिर्निव अयश्मावस्तेन ईशतमाङ्गसुपुंसो रुद्रसेते परिपूर्णक्तु ध्रुवानस्मिन् गोपदौ स्यात् वैवीर्यमानस्य वसुन् पाहि ओं श्रीलक्ष्मी पद्मावती गोदादेवी समेत वेङ्कटेश्वर स्वामिनः दिव्या क्षीरोदकेन मन्त्रमुलक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओम शांति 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 ओम अह पुरुषो अवै नारायणो कामयति प्रजाः सुजायते नारायणात् प्राणो जायते मनः सर्वेन्द्रियाणि च खं वायुर्ज्योतिरापः पृथिवी विश्वस्वयन्ते नारायणात् पादशालिच्चाः रुद्रावसवः सर्वाणि च छन्दांसि नारायणा देवासमुत्पद्यन्ते नारायणे प्रवर्तन्ते नारायणे प्रलीयन्ते ॐ अधविश्चो नारायणः दिशश्च नारायणः ऊर्ध्वश्च नारायणः अधश्च नारायणः अन्तर्बहिश्च नारायणः नारायण एवेदगुं सर्वं यद्भूतं नित्यभव्यं निष्कलो निरञ्जनो निर्विकल्पो निराख्यातयुषा पुरुषः पादस्यामृतं दिवे कृपादूर्वा बुधैः पुरुषः पादोऽस्येहाभावात् पुनः ततो विश्वचक्रामतो शासनानसने अभि तस्मात् विराजयत विराजो अधिपुरुषः सजातो अच्चरिच्चर पश्चात् भूमि मधोपुरः यत्पुरुषेण हविषा देवायज्ञमतन्वत वसन्तो अस्यासीदाज्यं ग्रीष्मयुग्मस्य रद्धरिः सप्तास्यासन् परितयः त्रिसप्तसमितः कृताः देवायज्ञं तन्वानाः अपत्नं पुरुषं वसुं तं यज्ञं परेषु प्रवक्षन्तो पुरुषं जातमग्रतः तेन देवा अयजन्त साध्याविषयुच्यते तस्मात् यज्ञाः सर्वभूतः संहृतं वृषदाज्यं वसूगं स्थागं चक्रे वायुव्याम् आरण्यान् ग्राम्याच्चये तस्मात् यज्ञाः सर्वभूतः रुचः सामानि जज्ञिरे छन्दांसि जज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मात् जाता अजावयः यत् धाता पुरस्ताज्जमुदाजहार चक्रत्र विद्वान् प्रतिसज्जतस्रः तमेवं विद्वान् अमृतयहमानि प्रथमान्यासं देहनागं महिमानः सजन्ते यत्र पूर्वे साध्याः सन्ति देवाः अभ्यः सम्भोगः पृथिव्यैरसाच्च विश्वकर्मणः समवर्ततादि तस्य त्वष्टाभिरधद्रूपमिति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महन्तम् आदित्यवर्णं तमसस्तु पारे तमेवं विद्वान् अमृतयः भवते नान्यः संधा विद्यते यनाय प्रजापतिच्छरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विज्ञात् तस्य देवा असन्वसे जीच्यते लक्ष्मीश्च पत्न्यौ अहोरात्रे अस्तिनाथ प्रभोगिनीं
श्रियं देवीमुपह्वये श्रीर्मान् देवी च शताम् कांसोऽस्मितां निरन्यप्राकारामात्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां ताभिमुपह्वये श्रियं चन्द्रां प्रभासां यशसां ज्वलन्तीं श्रियं लोकदेवतिष्ठामुदानां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे दशदां गृणे आदित्यवर्णे तपसो विजातो वनतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसा निदन्तो मायान्तरायाच्च बाह्याः अलक्ष्मीः उपैतुमां देवसकः कीर्ति च मणिना सह प्रादुर्भूतोऽर्थसिद्धये पुत्रपौत्रधनं धान्यम् अश्वस्वादिगवेरधम् प्रजानां भवसि माता आयुष्मन्तं करोतु मान् चन्द्राभां लक्ष्मीमीशानां सूर्याभां श्रियमीश्वरीं चन्द्रसूर्याग्निसर्वाभां श्रीमहालक्ष्मीमुपास्महे धनमग्निर्धनं वायु धनं सूर्यो धनं वसुः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सदा वर्षन्तु ते विभावरी दिवो अप्रस्य विच्युतः रोहन्तु सर्वबीजान्यव ब्रह्मविष्णो जयी पद्मप्रिये पद्मिनी पद्मासनस्था विपुलगजतटे पद्मपत्रायताक्षी गम्भीरावर्तना विस्तरभरणमिता शुभ्रवस्त्रोत्तरीया लक्ष्मीवक्त्रमित्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां सिद्धलक्ष्मीर्मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मीर्वरलक्ष्मी च प्रसन्ना मम सर्वदा वरकुशोपासमवीतिमुद्रां तदैर्वहन्तीं कमलासनस्तां बालार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहमज्जां जगदीश्वरीं तां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते नमस्तास्तिनो भवन्तु हरिः ॐ
Rama